అపసర అపసర నాయమపసరతి వయమేవ దూరతో యామః. అపసర అపసర अपसरतु कः देहः अहो आत्मा यदि देहः अन्नमयः सर्वोऽपि देहश्चण्डालप्रायः यद्यात्मा स हि सव्यव्यापि केवलो निष्क्रियश्च द्रौत कस्तावदपसरतु ब्रह्मैवागमिदं जगच्छ सकलं चिन्मात्रविस्तारितम् सर्वं चैतदविद्यया त्रिगुणया शेषं मया कल्पितम् इत्यं यस्य दृढा मतिः सुखतरे नित्ये परे निर्मले चाण्डालोऽस्तु स दुद्विजोऽस्तु गुरुरित्येषा मनीषा मम काश्यां हि काशते काशी काशी सर्वप्रकाशिका सा काशी विदिता येन तेन प्राप्ता हि काशी